निर्माण मोहाजित संग दोषा अध्यात्म विद्या मुक्ता सुख दुःख समे गच्छन्तु मनस्वस्थानीन्द्रियाणि प्रकृतिस्थानि कर्षति यद्वाप्नोति यच्चाभिक्रामतीश्वर वेदानि संयाति वायुरन्ध्राणि वाचयात् गोत्रं चक्षुस्पर्शनं च रसनं ध्यानमेव च आदेशाय मनस्याय विषयामुपसेवते उत्क्रामन्तं वापि भुञ्जानं वानुनादिकं विमृणानां न पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थां यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसा यदादित्यगतं तेजो जगद्भासते किलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्युन्मामकम् रामाविश्य भूतानि धारयाम्यहमोजसा उष्णामि चोषधि सर्वा सोमो भूत्वा रसात्मका अहं वैश्वानरो भूत्वा प्राणिनां देहासा प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वास्य चाहं हृदिसन्निविष्टो मत्तस्मृते ज्ञानमुपोहनं च वेदेश सर्वैर्वेद्यो वेदान्तकृद्वेदविदेव च दैवो पुरुषो लोकेशरसाक्षरेव च सरस्वतानि भूतानि भूतस्थो सर्वोच्यते उत्तमपुरुषत्वन्यः परमात्मेति भारतः यो लोकत्रयमाविश्य विभक्तैश्वरः यस्माच्चरमतीतोऽहमक्षरापतितोत्तमः ततोऽसि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सर्वमूढो जानाति पुरुषोत्तमः सर्वविद्यगतिमां सर्वभावेन भारतः विद्यगुरुतमं शास्त्रं विदमुक्तं मया नव एतनुद्वा बुद्धिमान् च ततः ओम तत्सते श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे शिक्षां संवादे पञ्चदशोऽध्यायः तस्य शिक्षार्पणमस्तु।